श्रीपादुकासहस्रे प्रभावपद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। शरणागत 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 सार्थवाहशीलां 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 श्रुतिसीमन्त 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 पदप्रसाधनार्हां पदप्रसाधनार्हां पदप्रसाधनार्हाम् अधिरङ्गम् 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 उपास्महे मुरारेः उपास्महे मुरारेः उपास्महे मुरारेः महनीयाम् महनीयां महनीयां तपनीयपादुके त्वां तपनीयपादुके त्वां तपनीयपादुके त्वाम् इह ये भवतीम् इह ये भवतीम् इह ये भवतीम् भजन्ति भक्त्या भजन्ति भक्त्या भजन्ति भक्त्या कृतिनः केशव कृतिनः केशव कृतिनः केशव पादुके नियुक्ताः पादुके नियुक्ताः पादुके नियुक्ताः कथयाम्ब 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 तिरोहितं तृतीयं तिरोहितं तृतीयं तिरोहितं तृतीयं नयनं त्रीणि नयनं त्रीणि नयनं त्रीणि मुखानि वा किमेषाम् मुखानि वा किमेषाम् मुखानि वा किमेषाम् मधुवैरि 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 परिग्रहेषु नित्यम् परिग्रहेषु नित्यम् परिग्रहेषु नित्यम् क्षमया त्वम् क्षमया त्वम् क्षमया त्वम् मणिपादुके समेता मणिपादुके समेता मणिपादुके समेता तदपि क्षमसे तदपि क्षमसे तदपि क्षमसे न किं परेषाम् न किं परेषाम् न किं परेषाम् त्रिदशादीश्वर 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 शेखरे निवेशम् शेखरे निवेशम् शेखरे निवेशम् द्वितयं प्रतियन्ति द्वितयं प्रतियन्ति द्वितयं प्रतियन्ति रङ्गभर्तुः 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 कतिचित् काञ्चन पादुके शरण्यम् कतिचित् काञ्चन पादुके शरण्यम् कतिचित् काञ्चन पादुके शरण्यम् अभयान्वितम् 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 अग्रिमं करं वा अग्रिमं करं वा अग्रिमं करं वा भवती शेखरितं भवती शेखरितं भवती शेखरितं पदाम्बुजं वा पदाम्बुजं वा पदाम्बुजं वा भरताश्वसनेषु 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 पादशब्दं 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 वसुधाश्रोत्र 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 समुद्भवो मुनीन्द्रः समुद्भवो मुनीन्द्रः समुद्भवो मुनीन्द्रः पठति त्वयि पठति त्वयि पठति त्वयि पादुके ततस्त्वं पादुके ततस्त्वं पादुके ततस्त्वं नियतं रामपदात् नियतं रामपदात् नियतं रामपदात् अभिन्नभूमा
अभिन्नभूमा अभिन्नभूमा मकुटेषु निविश्य मकुटेषु निविश्य मकुटेषु निविश्य दिक्पतीनां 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 पदमेव प्रतिपद्य पदमेव प्रतिपद्य पदमेव प्रतिपद्य दैत्यहन्तुः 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 परिरक्षसि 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 पादुके पदं त्वं पादुके पदं त्वं पादुके पदं त्वं कुवनुभिद्येत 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 गरीयसां प्रभावः गरीयसां प्रभावः गरीयसां प्रभावः जगतामभिरक्षणे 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 त्रयाणां त्रयाणां त्रयाणाम् अधिकारं मणिपादुके अधिकारं मणिपादुके अधिकारं मणिपादुके वहन्त्योः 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 युवयोः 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 परिकर्मकोटिलग्नं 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 चरणद्वन्द्वं चरणद्वन्द्वं चरणद्वन्द्वम् अवैमिरङ्गभर्तुः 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 पदरक्षिणि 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 वत्सलानिकामं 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 रघुवीरस्य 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 पदाम्बुजादपि त्वं पदाम्बुजादपि त्वं पदाम्बुजादपि त्वं यदसौ भरतः यदसौ भरतः यदसौ भरतः त्वयांशवत्वात् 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 न पुनस्तादृशं न पुनस्तादृशं न पुनस्तादृशम् अन्वभूद्वियोगम् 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 अभिगम्य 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 मुकुन्दपादुके त्वां मुकुन्दपादुके त्वां मुकुन्दपादुके त्वाम् अपनीतातप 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 वारणैः शिरोभिः वारणैः शिरोभिः वारणैः शिरोभिः हरितां पतयः हरितां पतयः हरितां पतयः दुरापमन्यैः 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 अनघच्छायम् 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 अवाप्नुवन्ति भोगम् अवाप्नुवन्ति भोगम् अवाप्नुवन्ति भोगम् अपहाय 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 सितासितानुपायान् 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 अरविन्देक्षण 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 पादुके महान्तः पादुके महान्तः पादुके महान्तः त्वदनन्यतया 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 भजन्ति वृत्तिं भजन्ति वृत्तिं भजन्ति वृत्तिं त्वदसाधारण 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 भोगसाभिलाषाः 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 प्रणमन्ति न वा प्रणमन्ति न वा प्रणमन्ति न वा विधेर्विपाकात्
विधेर्विपाकात् विधेर्विपाकात् य इमे रङ्गनरेन्द्र य इमे रङ्गनरेन्द्र य इमे रङ्गनरेन्द्र पादुके त्वाम् पादुके त्वाम् पादुके त्वाम् उपजातम् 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 अनुत्तमाङ्गमेषाम् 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 उभयेषामपि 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 चित्रमुत्तमाङ्गम् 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 तव केशवपादुके तव केशवपादुके तव केशवपादुके प्रभावः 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 मम दुष्कर्म च मम दुष्कर्म च मम दुष्कर्म च नन्वनन्तसारे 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 नियमेन तथापि नियमेन तथापि नियमेन तथापि पश्चिमस्य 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 प्रथमेनैव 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 पराभवं प्रतीमः पराभवं प्रतीमः पराभवं प्रतीमः अस्त्रभूषणतयैव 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 केवलं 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 विश्वमेतत् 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 अखिलं बिभर्ति यः अखिलं बिभर्ति यः अखिलं बिभर्ति यः अक्लमेन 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 मणिपादुके त्वया मणिपादुके त्वया मणिपादुके त्वया सोऽपि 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 शेखरतयैव धार्यते शेखरतयैव धार्यते शेखरतयैव धार्यते रामपादसहधर्मचारिणी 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 पादुके निखिल पादुके निखिल पादुके निखिल पातकच्छिदम् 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 त्वामशेषजगताम् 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 अधीश्वरीम् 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 भावयामि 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 भरताधिदेवताम् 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 चूडाकपाल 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 व्यतिषङ्गदोषम् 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 विमोचयिष्यन्निव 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 विष्णुपद्याः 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 कृतादरः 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 केशवपादरक्षे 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 बिभर्ति बालेन्दु बिभर्ति बालेन्दु बिभर्ति बालेन्दु विभूषणस्त्वाम् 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 त्वयैव नित्यम् त्वयैव नित्यम् त्वयैव नित्यम् मणिपादरक्षे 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 राजन्वती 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 सृष्टिरियं प्रजानाम् सृष्टिरियं प्रजानाम् सृष्टिरियं प्रजानाम् स्त्रीराज्यदोष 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 प्रशमाय नूनम् प्रशमाय नूनम् प्रशमाय नूनम्
निर्दिश्यसे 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 नाथविशेषणेन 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 बिभर्षि नित्यं बिभर्षि नित्यं बिभर्षि नित्यं मणिपादुके त्वं मणिपादुके त्वं मणिपादुके त्वं विश्वम्भरं धाम विश्वम्भरं धाम विश्वम्भरं धाम निजेन भूम्ना निजेन भूम्ना निजेन भूम्ना तवानुभावः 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 चुलकीकृतोऽयं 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 भक्तैरजस्रं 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 भवतीं दधानैः भवतीं दधानैः भवतीं दधानैः परस्य पुंसः परस्य पुंसः परस्य पुंसः पदसन्निकर्षे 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 तुल्याधिकारां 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 मणिपादुके त्वां मणिपादुके त्वां मणिपादुके त्वाम् उत्तंसयन्ति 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 स्वयमुत्तमाङ्गैः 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 शेषासमं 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 शेषगरुत्मदाद्याः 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 मुकुन्दपादाम्बुज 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 धारिणि त्वां धारिणि त्वां धारिणि त्वां मोहादनुत्तंसयतां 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 जनानां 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 मूर्ध्नि स्थिता मूर्ध्नि स्थिता मूर्ध्नि स्थिता दुर्लिपयो भवन्ति दुर्लिपयो भवन्ति दुर्लिपयो भवन्ति प्रशस्तवर्णावलयः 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 तदीयाः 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 भूमिश्रुतीनां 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 भुवनस्य धात्री भुवनस्य धात्री भुवनस्य धात्री गुणैरनन्ता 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 विपुला विभूत्या विपुला विभूत्या विपुला विभूत्या स्थिरा स्वयं स्थिरा स्वयं स्थिरा स्वयं पालयितुं क्षमानः पालयितुं क्षमानः पालयितुं क्षमानः सर्वं सह सर्वं सह सर्वं सह शौरिपदावनित्वं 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 स्थैर्यं कुलक्षोणिभृतां स्थैर्यं कुलक्षोणिभृतां स्थैर्यं कुलक्षोणिभृतां विधत्से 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 शेषादयस्त्वां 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 शिरसा वहन्ति शिरसा वहन्ति शिरसा वहन्ति पदप्रसूता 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 परमस्य पुंसः परमस्य पुंसः परमस्य पुंसः पृथ्वीमहिम्ना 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 मणिपादुके त्वं
मणिपादुके त्वं दैत्याधिपानां बलिनां किरीटा निक्षेपणं ते यदि नाभ्यनन्दन् रङ्केशपादावनि रङ्गधाम्नः सोपानतां प्राप्य वहन्त्यमीत्वा शेषो गरुत्मान् मणिपादपीठी त्वं चेति पादावनि विश्वमान्याः तुल्याधिकारा यदि किन्नु सन्तः त्वामेव नित्यं शिरसा वहन्ति परस्य पुंसः परमं पदं तत् बिभर्षि नित्यं मणिपादुके त्वं अन्यादृशां व्योमसदां पदानि त्वय्यायतन्ते यदिदं न चित्रं पादौ मुरारेः शरणं प्रजानां तयोस्तदेवासि पदावनि त्वं शरण्यतायाः त्वमनन्यरक्षा सन्दृश्यसे विश्रमभूमिरेका अन्येषु पद्मा कमलासनाद्यैः अङ्गेषु रङ्गाधिपतेः श्रितेषु पदावनि त्वाम् अधिगम्य जातम् पदं मुरारेः अधिदैवतं नः क्षणं सरोजे
क्षणं सरोजे क्षण क्षणं सरोजे क्षण पादुकेयः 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 कृतादरः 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 किं कुरुते भवत्याः किं कुरुते भवत्याः किं कुरुते भवत्याः अकिञ्चनस्यापि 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 भवन्ति शीघ्रं भवन्ति शीघ्रं भवन्ति शीघ्रं भ्रूकिङ्कराः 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 तस्य पुरन्दराद्याः तस्य पुरन्दराद्याः तस्य पुरन्दराद्याः वहन्ति ये वहन्ति ये वहन्ति ये माधवपादुके त्वां माधवपादुके त्वां माधवपादुके त्वाम् ऊह्यन्त एते ऊह्यन्त एते ऊह्यन्त एते दिवि निर्विघाताः दिवि निर्विघाताः दिवि निर्विघाताः हंसेन नित्यम् हंसेन नित्यम् हंसेन नित्यम् शरदभ्रभासा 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 कैलासगौरेण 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 ककुत्मता वा ककुत्मता वा ककुत्मता वा रुद्रं श्रितः रुद्रं श्रितः रुद्रं श्रितः देवगणः सरुद्रः देवगणः सरुद्रः देवगणः सरुद्रः पद्मासनं सोऽपि पद्मासनं सोऽपि पद्मासनं सोऽपि च पद्मनाभं च पद्मनाभं च पद्मनाभं सत्त्वामनन्तः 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 न पुनस्त्वमन्यं न पुनस्त्वमन्यं न पुनस्त्वमन्यं क एष पादावनि क एष पादावनि क एष पादावनि ते प्रभावः ते प्रभावः ते प्रभावः परस्य धाम्नः परस्य धाम्नः परस्य धाम्नः प्रतिपादनार्हां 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 वदन्ति विद्यां वदन्ति विद्यां वदन्ति विद्यां मणिपादुके त्वां मणिपादुके त्वां मणिपादुके त्वां यतस्तवैव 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 अधिगमे प्रजानाम् अधिगमे प्रजानाम् अधिगमे प्रजानाम् दूरी भवति दूरी भवति दूरी भवति उत्तरपूर्वमंहः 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 धन्या मुकुन्दस्य धन्या मुकुन्दस्य धन्या मुकुन्दस्य पदानुषङ्गात् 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 धनीयतायेन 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 समर्चितात्वं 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 वासस्तदीयः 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 मणिपादरक्षे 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 लक्ष्म्यालकामपि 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 अधरीकरोति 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 पदेन विष्णोः पदेन विष्णोः पदेन विष्णोः किमुते तरेषां किमुते तरेषां किमुते तरेषां विसृज्य संगं विसृज्य संगं विसृज्य संगं
समुपासते त्वाम् समुपासते त्वाम् समुपासते त्वाम् करोषितान् किं त्वम् करोषितान् किं त्वम् करोषितान् किं त्वम् अपेतकामान् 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 कालेन पादावनि कालेन पादावनि कालेन पादावनि सत्यकामान् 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 अभ्यासयोगेन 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 निगृह्यमाणैः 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 अन्तर्मुखैः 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 आत्मविदो मनोभिः आत्मविदो मनोभिः आत्मविदो मनोभिः मातस्त्वया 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 गुप्तपदं प्रभावात् गुप्तपदं प्रभावात् गुप्तपदं प्रभावात् अन्वेषयन्ति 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 आगमिकं निधानम् आगमिकं निधानम् आगमिकं निधानम् मूर्ध्नादधानाम् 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 मणिपादुके त्वाम् मणिपादुके त्वाम् मणिपादुके त्वाम् उत्तंसितं वा उत्तंसितं वा उत्तंसितं वा पुरुषं भवत्या पुरुषं भवत्या पुरुषं भवत्या वदन्ति केचित् वदन्ति केचित् वदन्ति केचित् वयमामनामः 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 त्वामेव साक्षात् त्वामेव साक्षात् त्वामेव साक्षात् अधिदैवतं नः अधिदैवतं नः अधिदैवतं नः मूर्ध्ना सतामधस्तात् मूर्ध्ना सतामधस्तात् मूर्ध्ना सतामधस्तात् उपरि च विष्णोः उपरि च विष्णोः उपरि च विष्णोः पदेन सङ्घटिता पदेन सङ्घटिता पदेन सङ्घटिता अदवीयसीं विमुक्तेः अदवीयसीं विमुक्तेः अदवीयसीं विमुक्तेः पदवीमवयन्ति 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 पादुके भवतीम् पादुके भवतीम् पादुके भवतीम् इति श्रीपादुकासहस्रे प्रभावपद्धतिः तृतीया। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।